रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। शुचि त्याग शौर्य सत्यादि गुण भावयुताः प्रीति प्रसादयुताः संस्कृत भाषा सेविनः प्रेयांसः श्रोतारः। अहं कार्यक्रमस्यास्य उद्घोषिका निधि झा समर्पयामि सर्वेभ्यः प्रतीक्षारतेभ्यः श्रोतृभ्यः स्वनमनाञ्जलिम्। भवतां भवतीनां च आकाशवाण्याः श्रव्य संस्कृत पत्रिकायाः संस्कृत साप्ताहिक्याः नूतने अस्मिन् अंके स्वागतम् अभिनन्दनं च। आयान्तु श्रीरामं नमस्कृत्य कार्यक्रमस्य शिवमयं सुन्दरं समारम्भं कुर्मः सुभाषितेन सह। तदिदं प्रस्तौति मम सहयोगी डॉक्टर रूपलाल शर्मा। यादृशैः सन्निविशते यादृशांश्चोपसेवते यादृगिच्छे च भवितुं तादृक् भवति पुरुषः। अर्थात मनुष्य जिस प्रकार के लोगों के साथ रहता है, जिस प्रकार के लोगों की सेवा करता है, जिनके जैसा बनने की इच्छा करता है, वैसा ही वह मनुष्य हो जाता है। सम्यक् प्रतिपादितं पंडित प्रवरेण उच्यते च सत्संगतिः कथय किं न करोति पुंसाम्। अयि रसरसिकाः बान्धवाः सम्प्रति अनुचलामः प्रसंग प्रभागं प्रति। तत्र हृदयाह्लादक स्वरेण भावसंवलितं प्रसंगं श्रावयति नरेन्द्र दत्त सेमवालः। अंगं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुला भरणं तमालम् अंगीकृताखिल विभू तिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल देवताया। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहिता निगता गतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर संभवाया। अहो दिव्यं सुमधुर स्वर स्वामिने साधुवादाः। यथा शोकदग्धस्य कृते सुहृद्दर्शनमेव औषधं भवति, तथैव संसार विषयक ज्ञान संवर्धनाय अस्माकं कृते वार्ता एव औषधम्। तर्हि शृण्मः सार संक्षिप्तां साप्ताहिकी वार्ता श्रृंखलाम्। नानाविध घटनाक्रमान् समादाय समुपस्थिता अस्ति अस्मदीया सहयोगिनी डॉक्टर सुषमा शर्मा। गोवा राज्ये शंघाई सहयोग संघटनस्य विदेशमन्त्रिणाम् उपवेशनं प्रचल्यते। कर्णाटक विधानसभीय निर्वाचनानां कृते प्रचाराभियानं चरमोत्कर्षे प्रचल्यते। प्रधानमन्त्रिणा नरेन्द्र मोदिना जनसभाः अपि सम्बोधिताः। ऑपरेशन कावेरी इति अभियानं संघर्षग्रस्त सूडानदेशात् 4,000-अधिकाः भारतीयाः सुरक्षितरीत्या निष्कासिताः। अखिलदेशे बुद्धपूर्णिमा सश्रद्धया आमानिता। राष्ट्रपतिना उपराष्ट्रपतिना प्रधानमन्त्रिणा च अवसरेऽस्मिन् देशवासिनः शुभासिताः। क्रीडामन्त्रिणा अनुराग ठाकुरेण खेलो इंडिया यूनिवर्सिटी गेम्स इति विगतवर्षाय
कृते प्रतीकचिह्नः शुम्भकरश्च प्रसारितः। उपराष्ट्रपतिः जगदीप धनखडः लन्दनदेशस्य 3 दिवसीय यात्रायै प्रस्थितः। साप्ताहिकीभिः वार्ताभिः अस्मान् उपकृतवत्यै धन्यवादाः। अयि संस्कृताभिमानिन्यः मातरः श्वसारश्च ज्ञानविज्ञान निदर्शनी इत्याख्ये साक्षात्कार प्रभागे अतिथिरूपेण समुपस्थितः अस्ति ज्योतिषाचार्यः डॉक्टर नवीन शर्मा महोदयः, यः महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिष विभागे प्राध्यापकः वर्तते। संवादं च अमुना समं साधयति अस्मदीय सहयोगी सुरेश चन्द्र शर्मा वर्यः। अयि संस्कृत सुरभारती समुपासकाः प्रियाः श्रोतृवर्याः, प्रभागेऽस्मिन् सर्वेषां श्रोतृवर्याणां हार्दिकम् अभिनन्दनं स्वागतं च। मित्राणि, आकाशवाण्याम् अस्माभिः सह संवादाय अद्य विराजन्ते हरियाणा प्रदेशस्थस्य महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिषाचार्याः डॉक्टर नवीन शर्मा वर्याः। नवीन शर्मा महाभागानाम् आकाशवाणी पक्षतः हर्षातिरेक अभिनन्दन वचोभिः हार्दिकम् अभिनन्दनं स्वागतं च करोमि। अहं सुरेश चन्द्र शर्मा। सर्वेभ्यः नमो नमः। आकाशवाण्याः सर्वेषां कार्यकर्तॄणां हार्दिकम् अभिनन्दनम्। येषां सहयोगेन संस्कृत समाचाराः आकाशवाणी माध्यमेन प्रसारयन्ते। कार्यक्रमेऽस्मिन् समुपस्थितानां डॉक्टर सुरेश शर्मणामपि अभिनन्दनं करोमि। शर्मा महोदयाः, संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् कर्म विना जीवनस्य किमपि लक्ष्यं न सिद्ध्यति। वयं पश्यामः यत् कर्म जीवनस्य मूलम्, अतः किन्नाम कर्म इति ज्ञातुं जिज्ञासा। कर्म सिद्धान्तानुसारं कर्म विना किमपि फलं नैव प्राप्यते। मानवेन कृतशुभाशुभकर्मणां फलानि इह जन्मनि पुनर्जन्मनि वा अवश्यमेव भोग्यानि भवन्ति। गीतानुसारं शुभाशुभकर्मणः चयनस्य अधिकारः मानवस्य एव वर्तते। अतः कर्मानुसारमेव शुभाशुभानि फलानि अपि प्राप्यन्ते। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तन कर्म क्रियमाण कर्मेति भेदत्वेन संजायते। अत्र प्राक्तन कर्मणो अपि भागद्वयं भवति। संचितकर्म प्रारब्धकर्म चेति। क्रियमाण कर्मभिरेव संचितकर्म प्रारब्धकर्म च निर्मीयते। अतः मानवेन क्रियमाण कर्मणां विषये एव चिन्तनीयम्। यतोहि क्रियमाण कर्मभिः योऽनुभवः प्राप्यते सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। एवं प्रकारेण अनेकेषु जन्मसु कृतानां शुभाशुभकर्मणां संस्काराः मनसि संगृहीताः जायन्ते। बहुशोभनम्। आचार्यवर्याः, कर्म कतिविधम् इत्यस्मिन् विषये अपि शास्त्रवचनम् उपस्थापयन्तु। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तन कर्म क्रियमाण कर्मेति द्विविधं भेदत्वेन जायते। प्राक्तन कर्मणो अपि वयं विभागद्वयं कर्तुं शक्नुमः। संचित कर्म प्रारब्ध कर्म चेति। एवं प्रकारेण ज्योतिषमर्मज्ञैः जन्मजन्मान्तरेषु अर्जितानां कर्मणां मुख्यरूपेण त्रयो भेदाः स्वीकृताः। क्रियमाण कर्म, संचित कर्म, प्रारब्ध कर्म च। प्रप्रथमं क्रियमाण कर्म। वर्तमान जीवने मानवः स्वेच्छानां पूर्त्यर्थं निरन्तररूपेण प्रयत्नशीलो भवति। वर्तमान जीवने वयं यानि कर्माणि कुर्मः तानि सर्वाणि क्रियमाण कर्माणि कथ्यन्ते। पुनश्च संचित कर्म। क्रियमाण कर्मभिः यः अनुभवः प्राप्यते सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। अनेन प्रकारेण अनेकेषु जन्मसु कृताः शुभाशुभकर्मणां संस्कारः मनसि संगृहीताः जायन्ते, येन मनसः एव एको भागः निर्मीयते। संस्काराणाम् अयं संग्रहः संचितकर्मेति कथ्यते। पुनर्जन्मनि नवजीवनम् एतेभ्यः संचितकर्मेभ्यः अल्पांशभोगस्य कारणेन प्राप्यते। पुनश्च तृतीये प्रारब्धकर्म।
पूर्वजन्मनि अस्माभिः कृतसञ्चितकर्मणामयः कर्मफलांशः न भोक्तः तस्य भोगार्थं जीवेन प्राणिना वा नवीन शरीरधारणं क्रियते यतो हि नवशरीरधारणं विना एतेषां भोगं न कर्तुं शक्यते। अयमेव फलांशः प्रारब्धकर्मेति उच्यते। अनेन प्रकारेण क्रियमाण कर्मभिरेव सञ्चितकर्म प्रारब्धकर्म च निर्मीयेते। अतः मानवेन उभयकर्मणोः चिन्तां न कृत्वा क्रियमाणकर्मणः विषये एव चिन्तनीयम्। क्रियमाणकर्मेव सुष्ठुरूपेण करणीयम् यस्मात् वर्तमानं भविष्यं च सकारात्मकम् उन्नतिदायकं च भविष्यतीति। शर्मा महोदयाः कृपया कर्म सिद्धान्तस्य इतोपि गहन दृष्टिं स्पष्टीकुर्वन्तु। सुकर्मणा व्यक्तेः पूर्ण संतुलितः च विकासो भवति। गृहे परिवारे च सुखमय वातावरणस्य निर्माणं जायते येन अस्माकं परिवारः देशः सुदृढः समृद्धश्च भवति। राष्ट्रस्य प्रगत्यर्थम् आर्थिक सम्पन्नतां प्राप्त्यर्थं च आवश्यकं भवति यत् सुकर्मणः नूतनावसराः उत्पादनीयाः येन अस्माकम् अर्थव्यवस्थायाः समाजस्य च विकासो भवेत्। मानवजीवनस्य प्रत्येकस्मिन् क्षेत्रे कर्मणः महत् योगदानं वर्तते। कर्म विना धर्मार्थ काम मोक्ष पुरुषार्थ चतुष्टयमपि न सम्भवति। आचार्य महोदयाः कर्मणः वैशिष्ट्यं प्रतिपादयन् कर्म विषये इतोपि स्पष्टीक्रियताम् यत् मानवेन कथं कर्म करणीयम्। अस्माभिः सर्वदैव ध्यातव्यं यत् भाग्यस्य अपेक्षया कर्मणः महत्त्वम् अधिकं वर्तते। कर्म तु मानवस्य हस्ते अस्ति परन्तु भाग्यं कदा प्रस्फुटितं भविष्यति इति न जाने। अतः कदापि भाग्यस्य प्रतीक्षा न करणीया। सर्वदैव पूर्ण मनोयोगेन कर्म करणीयम्। जीवनस्य उन्नतिः भाग्यस्य प्रतीक्षया न अपितु कर्मणैव सम्भवति। वारं वारं कर्मणा साफल्यम् अवश्यमेव प्राप्यते। अतीव शीघ्रतायां कदापि किमपि कर्म न करणीयम्। यतो हि शास्त्रेषु उक्तमस्ति यत् सहसा विदधेत् न क्रियां विवेकः परमापदां पदम्। शास्त्रवचनं वर्तते यत् यः जनः मित्रैः आप्तपुरुषैः वा परामर्शं स्वीकृत्य स्वबुद्धया विचारं कृत्वा कर्म करोति स लक्ष्म्याः यशसः वा पात्रं भवति। मान्यवर्याः कर्म विषये भवद्भिः ख्यापितैः शास्त्रीयवचनैः वयम् आनन्दिताः। एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्यसमयः कल्पितः। तदर्थम् आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। पुनरेकवारम् आकाशवाण्याः सर्वेषां कार्यकर्तॄणां प्रबन्धसमिते सदस्यानां विशेषतः डॉक्टर सुरेश शर्मणां हार्दिकं धन्यवादं करोमि यत् अस्मिन् परिचय कार्यक्रमे माम् आहूतवान्। नमो नमः। अवश्यमेव सज्जनानां संगः शुभकारी भवतीति गणितज्ञानाम् आचार्याणाम् उपस्थितिः नितान्तम् अस्मदुपकारिणी। अतः आचार्येभ्यः सौहार्दं धन्यताम् आविष्करोमि। अयि संस्कृत ऋद्विजः मनोज्ञ वार्ता श्रवण कौतुकान्तः करणाश्च आयान्तु तावत् संस्कृत दिग्दर्शन प्रभागे यत्र विश्वस्मिन्नपि विश्वे संस्कृत संरक्षणाय संवर्धनाय च अविच्छिन्न रूपेण आधुनिके जगति अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। केन्द्रीय संस्कृत विश्वविद्यालयस्य देवप्रयागस्थेन श्री रघुनाथ कीर्ति परिसरेण शुक्रवासरे धर्मसम्राट् स्वामी करपात्री महाराज स्मृतौ एकं व्याख्यानम् आयोजितम्। अस्मिन् व्याख्याने पाणिनि शोध संस्थानस्य संस्थापिका डॉक्टर पुष्पा दीक्षित महोदया ज्ञानपूर्णं वक्तव्यं प्रस्तुतवती। गुजरात साहित्य अकादम्या अहमदाबादे षोडश संस्काराणां विशेष चर्चायै द्विदिवसीया कार्यशाला समायोजिता। मे मासस्य 4-5 दिने आयोजितायाम् अस्यां कार्यशालायां प्रतिभागिनः सोत्साहं सम्मिलिताः अभवन्। स्वतन्त्रतायाः
अमृत महोत्सवस्य अन्तर्गतं राजस्थान संस्कृत अकादम्या राज्यस्तरीयः सम्मान समारोहः समायोजितः। अयं कार्यक्रमः शुक्रवासरे जयपुरनगरस्थे अकादमी परिसरे सम्पन्नः। कविकुलगुरुः कालिदास संस्कृत विश्वविद्यालयस्य कुलगुरुः आचार्य मधुसूदन पेन्नावर्यः करवीरपीठ शंकराचार्याणां करकमलाभ्यां शास्त्रिपुरस्कारेण सम्मानितः। श्रुता अस्माभिः संस्कृत जगतः नानाविध सम्बन्ध सन्दर्भिताः वार्ताः। बालकाः सर्वदा उदार सरल स्वभावाः प्रसन्न हृदयाः कविता प्रेमिणः भवन्ति। अतः तान् बालकविताभिः आनन्दयितुम् उपतिष्ठते डॉक्टर साधना शर्मा। बालाः, अद्य अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति अक्षरमाला। अक्षरमालां कथयामि, व्यञ्जनानि वर्णयामि। अक्षरमालां कथयामि, व्यञ्जनानि वर्णयामि। कृष्णः कथयति कख गघङ्ग, चित्रा वदति चछ जछय, टॉमः ब्रवीति टठ डठण, तारा भणति तत्थतना। पवनः पठति प फ प फम, यास्कः वदति यरलव। शङ्कर आह शशसः, व्यञ्जनानि वर्णयामि। अहो मोमुद्यन्ते नश्चेतांसि, सहार्द सौहार्दं साधुवादान् आविष्करोमि डॉक्टर साधनायै। अयि भाषाशास्त्र भिषजः श्रोतारः, एकं भारतं श्रेष्ठं भारतम् इत्यस्मिन् मम सहयोगिनी मुदिता बेतालः प्रस्तौति संस्कृत हिन्दी मराठी भाषासु कानिचन वाक्यानि। प्रथमं वाक्यमस्ति अस्माकं भारतदेशः प्राचीनतमः अस्ति। पहला वाक्य है हमारा भारत देश बहुत प्राचीन है। मराठी में आपला भारत देश प्राचीन आहे। द्वितीयं वाक्यमस्ति एषः विश्वस्य विशालः गणतंत्र देशः अस्ति। दूसरा वाक्य है यह विश्व का विशाल गणतंत्र देश है। मराठी में भारत देश विश्वचा विशाल लोकतंत्र देश आहे। तृतीयं वाक्यमस्ति अत्रैव वेदानां प्रादुर्भावः अभवत्। तीसरा वाक्य है यही वेदों का उद्भव हुआ। मराठी में इथेच वेदांचा निर्माण झाला। चतुर्थं वाक्यमस्ति भारतस्य महिमा अवर्णनीया अस्ति। चौथा वाक्य है भारत की महिमा अवर्णनीय है। मराठी में भारताची महिमा शब्दांच्या पलीकडे आहे। पंचमं वाक्यमस्ति अस्य गौरवम् अतुलनीयमस्ति। पांचवा वाक्य है भारत का गौरव अतुलनीय है। मराठी में भारताचा गौरव अतुलनीय आहे। मधुर वाक्यानां सुमधुर रीत्या श्रावयित्र्यै साधुवादाः। अयि अन्वीक्षण पराः बान्धवाः, साम्प्रतं प्रस्तूयते आन्वीक्षिकी प्रभागः। अत्र क्रमे वर्तमान सप्ताहे घटिताः अविस्मरणीयाः इतिहासगताः वृत्तान्ताः सविशेषं स्मर्यन्ते तावत् श्रूयन्ताम्। मई मासस्य प्रथमे दिनाङ्के सम्पूर्णे अपि विश्वस्मिन् अन्ताराष्ट्रिय श्रमिक दिवसः आमन्यते। भारते तावत् श्रमिक दिवसस्य आचरणं 23+1920तमतः वर्षतः जायमानमस्ति। मई मासस्य चतुर्थे दिनाङ्के आसीत् स्वतन्त्रता सेनानिनः कर्णाटकस्य प्रथम मुख्यमन्त्रिणः च क्यासंबल्ली चेंगलुरैया रेड्डिनः जन्मदिवसः। मई मासस्य पंचमे दिनाङ्के बुद्ध पूर्णिमा इति पर्व अशेषे हि विश्वस्मिन् आमान्यते। करुणायाः प्रतिरूपः भगवान् बुद्धः अस्मभ्यं ज्ञानस्य, सहिष्णुतायाः, सद्गुणस्य च मार्गं प्रदर्शयति। प्रियाः सहृदयाः, सम्प्रति यथाक्रमं कार्यक्रमस्य उपसंहरण कालं प्रति समायाताः वयम्। सत्रस्यास्य विषये कृपया
भवतां प्रतिस्पन्दान् संस्कृतसाप्ताहिकी@gmail.com इति ईमेल माध्यमेन प्रेषयन्तु इति प्रार्थये। अस्य कार्यक्रमस्य चरमसोपाने भगवन्तं बुद्धं नमस्कृत्य सप्ताहानन्तरं नवीन वार्ताभिः नवोल्लासेन च पुनर्मिलिता स्मः इति आश्वासयन्ती विरमामि। जयतु संस्कृतं, जयतु भारतम्।